ஸ்ரீ ஆதிசங்கர பகவத்பாதர்கள் அருளிய கனகதாரா ஸ்தோத்திரம். அங்கம் ஹரேஹே புலகபூஷணமாஸ்ரயந்தி பிருங்காங்கனேவ முகுலாபரணம் தமாலம் அங்கீகிருதாகில விபூதிரபாங்கலீலா மாங்கல்யதாஸ்து மம மங்களதேவதாயாः முக்தா முஹு விதததி வதனே முராரேः பிரேமத்ரபா பிரணிஹிதானி கதாகதானி மாலாதுஷோः மதுகரீவ மகோத்பலேயா சஹமே ஸ்ரீயம் திசது சாகர சம்பவாயாः அஹமீலிதாட்சமதிகம்ய முதா முகுந்தம் ஆனந்தகந்தமனிமேஷமனங்கதந்திரம் ஆகேகரஸ்திதகனீனிகபக்ஷ்மநேத்திரம் பூத்தி भवेन्मम भुजाङ्गशयाङ्गनायाः बाह्वन्तरे मुदिजितः शतकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहुतु मे कमलालयायाः कालाम्बुदालिललितो रसिकैटभारेः धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजिमधुमाथिनि मन्मथेन मय्यापतेत्यधिकमन्थरमीक्षणार्थं मन्दालसञ्चमकरालयकन्यकायाः विश्वामरेन्द्रपदविभ्रमदानवदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्थम् इन्दीवरोदरसहोदरमिन्दिरायाः इष्टावशिष्टमतयोऽपि यया दयार्धदृष्ट्या त्रिविष्टपदं सुलभं लभन्ते दृष्टिः प्रकृष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टरायाः दद्याद्दयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशो विषण्णे दुष्कर्म घर्ममपनीय चिराय दूरं नारायणप्रणयिनीनयनाम्बुवाहः गीर्देवतेति गरुडध्वजसुन्दरीति शाकम्बरीति शशिशेखरवल्लभेति सृष्टिस्थितिः प्रलयकेलुषि संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मबलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभारणायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै नमोऽस्तु हेमाम्बुजपीठिकायै नमोऽस्तु भूमण्डलनायिकायै नमोऽस्तु देवादिदयापरायै नमोऽस्तु शङ्कार्धयुधवल्लभायै नमोऽस्तु देवी भृगुनन्दनायै नमोऽस्तु विष्णोरसिस्थितायै नमोऽस्तु लक्ष्मीकमलालयायै नमोऽस्तु दामोदरवल्लभायै नमोऽस्तु कान्त्यै कमलेक्षणायै नमोऽस्तु भूत्यै भुवनप्रसूत्यै नमोऽस्तु देवादिभिरर्चितायै नमोऽस्तु नन्दात्मजवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानि विभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरितोद्धरणोद्यतानि मामेव मानरंशं कलयन्तु मान्ये। यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैः त्वां मुरारिहृदयेश्वरीं भजे। सरसिजनिलये सरोजहस्ते धवलतमांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिगरिप्रसीद मह्यं दिग्गस्तिभिः कनककुम्भमुखावसृष्टस्वर्वाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीम् अशेषलोकाधिनाथगृहिणीम् अमृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरितरङ्गितैः अपाङ्गैः अवलोके मामकिञ्चनानां प्रथमं मात्रम् अकृत्यं दयायाः स्तुवन्ति ये तुदिभिरमिभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभाजिनः भवन्ति ते भुवि विभादशायाः स्तुवन्ति ये तुदिभिरमिभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनः भवन्ति ते भुवि बुधं भाविताशयाः। कनकधारास्तोत्रं सम्पूर्णम्।